ராதே கிருஷ்ணா. அனைவருக்கும் நமஸ்காரம். இன்று புரட்டாசி மாதம் முதல் சனிக்கிழமை. புரட்டாசி மாதமே பெருமாளுக்கு உரிய மாதம். இந்த மாதத்தில் நாம் தினந்தோறும் பெருமாளையும் தாயாரையும் பூஜிக்க நம்முடைய தாய் தந்தையராகிய எம்பெருமானும் பிராட்டியும் நமக்கு நல்ல ஆசி வழங்குவார்கள். தினமும் அச்சுதா, கேசவா, கோவிந்தா என்று பெருமாளுக்கு இருக்கும் பல நாமங்களை நாம் சொன்னாலே அவனுடைய மனம் குளிரும். அப்பேற்பட்ட கருணைக்கடல் நம் பெருமான். பெருமாள் அவன் நாமாவிலேயே வாசம் செய்கிறான் என்பது ஆச்சாரியர்களின் வாக்கு. ஆழ்வார்கள் பாசுரங்களில் அவர்கள் பெருமாளை எவ்வாறெல்லாம் கொண்டாடுகின்றனர். கிருஷ்ணலீலைகளை நினைத்தாலே மனதில் சந்தோஷம் பொங்கும். இந்த புரட்டாசி மாதம் முழுவதும் நாம் பெருமாளின் பாசுரங்களை கூறுவோம், அவனுடைய லீலைகளை கேட்போம், அவனுடைய நாமாக்களை பாடுவோம். பெருமாளின் சிந்தனையிலேயே எப்பொழுதும் இருந்து பக்தி தொண்டு செய்து திவ்ய தம்பதியின் மனத்தை குளிர்விப்போம். வாருங்கள், இன்று நாம் அவனுடைய பல நாமாக்கள் அடங்கிய அழகிய அச்சுத அஷ்டகத்தை கற்க உள்ளோம். இம்மாதம் முழுவதும் அவன் நாமம் பாடி அவன் திருவடியில் நாம் பக்தி செய்வோம். ராதே கிருஷ்ணா. அச்சுதம் கேசவம் ராமநாராயணம் கிருஷ்ணதாமோதரம் வாசுதேவம் ஹரிம். அச்சுதம் கேசவம் ராமநாராயணம் கிருஷ்ணதாமோதரம் வாசுதேவம் ஹரிம். ஸ்ரீதரம் மாதவம் கோபிகாவல்லபம் जानकीनायकं रामचन्द्रं भजे. श्रीधरं माधवं गोपिकावल्लभं जानकीनायकं रामचन्द्रं भजे. अच्युतं केशवं सत्यभामाधवं माधवं श्रीधरं राधिकारादितम्. अच्युतं केशवं सत्यभामाधवं माधवं श्रीधरं राधिकारादितम्. इन्दिरामन्दिरं चेतसा सुन्दरं देवकीनन्दनं नन्दजं सन्ददे. इन्दिरामन्दिरं चेतसा सुन्दरं देवकीनन्दनं नन्दजं सन्ददे. विष्णवे जिष्णवे शाङ्किने चक्रिणे रुक्मिणी रागिणे जानकी जानये. विष्णवे जिष्णवे शाङ्किने चक्रिणे रुक्मिणी रागिणे जानकी जानये. वल्लवी वल्लभायार्चितायात्मने कंसविद्वंसिने वंशिने ते नमः. वल्लवी वल्लभायार्चितायात्मने कंसविद्वंसिने वंशिने ते नमः. कृष्ण गोविन्द हे राम नारायण श्रीपते वासुदेवाजित श्रीनिधे. कृष्ण गोविन्द हे राम नारायण श्रीपते वासुदेवाजित श्रीनिधे. अच्युतानन्द हे माधवाधुक्षज द्वारकानायक द्रौपदी रक्षक. अच्युतानन्द हे माधवाधुक्षज द्वारकानायक द्रौपदी रक्षक. राक्षरक्षोभित सीतया शोभितो दण्डकारण्यभूपुण्यताकारण. राक्षसक्षोभित सीतया शोभितो दण्डकारण्यभूपुण्यताकारण. लक्ष्मणेनान्वितो वानरौ सेवितो ग्रस्तसम्पूजितो राघव पातु मां. लक्ष्मणेनान्वितो वानरौ सेवितो ग्रस्तसम्पूजितो राघव पातु मां. धेनुकारिष्टकानिष्टकृद्वेषिहा केशिहा कंसहृद्वंशिकावादक. धेनुकारिष्टकानिष्टकृद्वेषिहा केशिहा कंसहृद्वंशिकावादक. पूतना कोपखसूरजाखेलनो। बालगोपालक पातु मां सर्वदा। पूतना कोपकसूरजाकेलनु बालगोपालक पातु मां सर्वदा। विद्युद् उद्योतवत् प्रस्फुरद्वाससं प्रावूढं बोधवत् प्रोलसद्विग्रहं। विद्युदुद्योतवत् प्रस्फुरद्वाससं प्रावूढं बोधवत् प्रोलसद्विग्रहं। वन्यया शोभितोरस्थलं लोहिताङ्घ्रिद्वयं वारिजाक्षं भजे। वन्यया शोभितोरस्थलं लोहिताङ्घ्रिद्वयं वारिजाक्षं भजे। कुञ्चितैः कुन्तलैर्भ्राजमानाननं रत्नमौलिं लसत्कुण्डलं गण्डयो। कुञ्चितैः कुन्तलैर्भ्राजमानाननं रत्नमौलिं लसत्कुण्डलं गण्डयो। हारकेयूरकं कङ्कणप्रोज्ज्वलं किङ्किणीमञ्जुलं श्यामलं तं भजे। हारकेयूरकं कङ्कणप्रोज्ज्वलं किङ्किणीमञ्जुलं श्यामलं तं भजे। अच्युतस्याष्टकं यः पठेदिष्टदं प्रेमतः प्रत्यहं पुरुषसस्पृहम्। अच्युतस्याष्टकं यः पठेदिष्टदं प्रेमतः प्रत्यहं पुरुषसस्पृहं। वृत्ततः सुन्दरं कर्तुविश्वम्भरस्तस्य वश्यो हरिर्जायते सत्वरं। वृत्ततः सुन्दरं कर्तुविश्वम्भरस्तस्य वश्यो हरिर्जायते सत्वरम्। इति श्री अच्युताष्टकं सम्पूर्णम्। श्रीमन्नारायणाय नमः। गोविन्दाय नमः।